सर्वेषां कृते मम नमस्कारः। गतवर्गे वयं स्वराक्षराणि पठितवन्तः, अतः औ पर्यन्तं पठितवन्तः। अनन्तरं अनुस्वारसहितं स्वराक्षरं, विसर्गसहितं स्वराक्षरं, स्वराक्षरम् अनुस्वारसहितं स्वराक्षरं, विसर्गसहितं स्वराक्षरं वयं पठितवन्तः। लेखनं पठितवन्तः, उच्चारणम् अपि पठितवन्तः। सर्वे प्रतिदिनं लेखनाभ्यासं कुर्वन्तु, तदा शीघ्रं भवन्तः संस्कृतं पठितुं शक्नुवन्ति, सम्यक् उच्चारणं कर्तुं शक्नुवन्ति। अस्तु, अद्यतनवर्गस्य आरम्भं कुर्मः। अक्षरं त्रिविधं, गतवर्गे उक्तवन्तः अक्षरं त्रिविधं किं किं? स्वराक्षरं, व्यञ्जनाक्षरम्, अनन्तरं संयुक्ताक्षरम्। अक्षरम् अक्षराणि, फलं फलानि, एवम् अक्षरम् अक्षराणि बहुवचनम् इति वदामः। फलं फलानि, पुष्पं पुष्पाणि, एवम् अक्षरम् अक्षराणि, स्वराक्षराणि, व्यञ्जनाक्षराणि, संयुक्ताक्षराणि इति अक्षराणि त्रिविधानि सन्ति। स्वराक्षरं नाम आङ्ग्लभाषायां वोवल्स् इति वदामः, व्यञ्जनाक्षरम् इति चेत् कान्सनेण्ट्स् इति वदामः, संयुक्ताक्षरं कञ्जन् कान्सनेण्ट्स्, एवं त्रिविधम्। गतवर्गे लास्ट् क्लास् स्वराक्षरं पठितवन्तः, अद्य वयं व्यञ्जनाक्षरं पठामः। स्वराक्षरे अनुस्वारसहितम्, अनन्तरं विसर्गसहितं पठितवन्तः। अतः स्वराक्षरम् अनुस्वारः विसर्गः। इदानीं स्वराक्षरम् एकवारं पुनस्मारणं कुर्मः, रिवैस् कुर्मः, अनन्तरं नूतनं पठामः। इदानीं द्वादश अक्षराणि पठितवन्तः, तत्र अ रक्तवर्णे अस्ति, ह्रस्वाक्षरम् अस्ति। अनन्तरम् आ दीर्घाक्षरम् अस्ति, इ ह्रस्वाक्षरम् अस्ति, ई दीर्घाक्षरमस्ति, उ ह्रस्वाक्षरमस्ति, ऊ दीर्घाक्षरमस्ति, ऋ ह्रस्वाक्षरमस्ति, ऋ दीर्घाक्षरमस्ति, ए ऐ ओ औ सर्वं दीर्घाक्षरम्। ए दीर्घाक्षरम्, ऐ दीर्घाक्षरम्, ओ दीर्घाक्षरम्, औ दीर्घाक्षरम्। अनन्तरं तत्र अनुस्वारम् उपरि बिन्दु स्थापयामः, अम् आम् इम् ईम् एवम् आगच्छति। विसर्गं स्थापयामः, तदा अह आह इः ईः उः ऊः ऋः ऋः एः ऐः ओः औः एवं तस्य उच्चारणं भवति। गतवर्गे पठितवन्तः, अद्य व्यञ्जनाक्षरं पठामः। व्यञ्जनाक्षराणि तत्र त्रयत्रिंशत् व्यञ्जनाक्षराणि सन्ति, 33 कान्सनेण्ट् लेटर्स्, 33। तत्र वर्गरूपेण ग्रूप् रूपेण भवति, कवर्गः, चवर्गः, टवर्गः, तवर्गः, पवर्गः एवं पञ्च। अनन्तरं पृथक् अक्षराणि, वर्गः ग्रूप् न भवति, पृथक् अक्षराणि सपरेट् लेटर्स् अष्ट सन्ति, या वा रा ला शा शा सा हा एवम् आहत्य टोटल् 33 लेटर्स्। अद्य वयम् एतानि अक्षराणि पठामः, लेखनं पठामः, उच्चारणं पठामः। कवर्गः नाम ग्रूप् आफ् का लेटर्स्, कवर्गः इत्युक्ते ग्रूप् आफ् का लेटर्स्।
एक ग्रुप मध्ये पंच अक्षराणि, देर आर फाइव लेटर्स इन अ ग्रुप, इन कवर्ग फाइव लेटर्स, क ख ग घ ङ, चवर्ग फाइव लेटर्स, च छ ज ज ञ, टवर्ग फाइव लेटर्स, ट ठ ड ढ ण, टवर्ग फाइव लेटर्स, त थ द ध न, पवर्ग पंच अक्षराणि फाइव लेटर्स, प फ ब भ म, आहत्य पंचविंशति अक्षराणि वर्गीय व्यंजनानि त्र पंचविंशति सन्। प्रथमं एतानि अक्षराणि वयं पठामः, उच्चारणं लेखनं द्वयमपि पठामः। इदानीं कवर्गः, प्रथम अक्षरं कवर्गः, चवर्गः, टवर्गः, तवर्गः, पवर्गः, तत्र प्रथम अक्षरं प्रथमं पठामः। इदानीं प्रथम अक्षरं किं? क च ट त प, वर्गस्य प्रथमाक्षरम्। इदानीं प्रथमं क, उच्चारणं क, कथं लिखामः इति पश्यामः। बहु सरलमेव, प्रथम स्टेप् अस्ति, सोपानमस्ति टि, द्वितीयसोपानम् अष्ट, तत् अष्ट किं कुर्मः? टि मध्ये, शयनस्थितिमध्ये स्थापयामः, स्लीपिङ्ग् पोसिशन्। अनन्तरं टि मध्ये एय्ट् अस्ति किल, अष्ट, तत्र अन्तिमे किञ्चित् कट् कुर्मः, इदानीं टि मध्ये योजयामः, टि मध्ये योजयामः, एतदेव क। इदानीं प्रथमसोपानमस्ति टि, द्वितीयसोपानम् अष्ट, तत् शयनस्थितिमध्ये भवति, अनन्तरं कार्नर् मध्ये किञ्चित् कट् कुर्मः, इदानीं टि मध्ये स्थापयामः, एतदेव किं भवति? क, क इति तस्य उच्चारणम्। इदानीम् अग्रिमाक्षरमस्ति च, तस्य कथं लेखनं पश्यामः। प्रथमं शयनरेखा, स्लीपिङ्ग् लैन्, अनन्तरं यु, अनन्तरं टि, त्रयं योजयति तदेव च भवति, एतदेव च, च लेखनार्थं सोपानत्रयं, त्री स्टेप्स्। प्रथम स्टेप् शयनरेखा, द्वितीय स्टेप् यु, तृतीय स्टेप् टि, सर्वं योजयति च भवति, च भवति, क जानीमः, इदानीं च अक्षरं जानीमः। अग्रिमाक्षरं त, तस्य लेखनार्थं प्रथमं टि लिखामः, अधः सि लिखामः, टि सि, छात्राः किं कुर्वन्ति? विद्यालये पठन्ति, यदा पठनं समाप्तं विद्यालये किं यच्छति, किं ददाति? टि सि ददाति। छात्रः किं वदति? टाटा वदति, टा निमित्तं टि सि, टि सि लिखति, तद् ट भवति, ट निमित्तं सोपानद्वयं, टि अधः सि। इदानीम् अक्षरत्रयं पठितवन्तः, क च ट, अग्रिम अक्षरम् अस्ति त, आङ्ग्लभाषायां स्माल् हेच् इति वदामः, स्माल् हेच् लिखामः किल, तत् लिखामः, तद् उल्टा कुर्मः, उपरि रेखा, एतदेव त,
एतदेव निमित्तं सोपानत्रयं किल प्रथमं किं कुर्मः स्माल् हेच् लिखामः तद् किं कुर्मः रिवर्स् कुर्मः उल्टा स्माल् हेच् प्रथमसोपानं तस्य उपरि रेखा एवं त अक्षरनिमित्तं सोपानद्वयम् उल्टा हेच् उल्टा स्माल् हेच् उपरि रेखा त इदानीं क च ट त पठितवन्तः इदानीं प इदानीं पश्यतु त अस्ति किल त निमित्तं प्रथमं किं स्माल् हेच् अस्ति तस्य उल्टा कुर्मः इदानीं तद् वर्टिकल् करोतु पोसिशन् चेञ्ज् करोतु उपरि रेखां करोतु एतदेव प सा डैव् करोति चेत् पा भवति सा अस्ति किल तद् डैव् स्विमिङ्ग् पूल् मध्ये डैव् करोति एवं तस्य विपरीतं करोति डैरेक्षन् विपरीत डैरेक्षन् भवति तदा त प भवति इदानीं पञ्च अक्षराणि पठितवन्तः किं किं क च क क प अग्रिम द्वितीय अक्षरं वर्ग द्वितीय अक्षरं वर्ग प्रथमाक्षरं पठितवन्तः इदानीं वर्ग द्वितीयाक्षरं पठामः तस्य उच्चारणं प्रथमाक्षरं यदा करोति बहु सामान्यं करोति तत्र स्ट्रेन् न करोति उच्चारणे किन्तु द्वितीयाक्षरं यदा करोति किञ्चित् प्रेशर् कृत्वा स्ट्रेन् कृत्वा उच्चारणं भवति प्रथम क अस्ति द्वितीय अक्षरं ख इति भवति ख प्रथम च द्वितीयाक्षरं छ प्रथम ट द्वितीय अक्षरं ठ प्रथम त द्वितीयाक्षरं ठ प्रथम अक्षरं प द्वितीयाक्षरं ठ किञ्चित् स्ट्रेन् भवति स्ट्रेस् भवति प्रेशर् कृत्वा उच्चारणं कुर्मः तदा द्वितीयाक्षरं भवति द्वितीयाक्षरं भवति इदानीं तस्य लेखनं कथं पश्यामः इदानीं ख उच्चारणं किं ख उल्टासि प्रथमसोपानम् उल्टासि अनन्तरं पाट् अस्ति किल घटः अस्ति किल तस्य अधस्तनभागः अधोभागः अस्ति एवम् एक शेप् अनन्तरं टी टी उपरि अपि स्पर्शनं करोति एक्स्टेण्ड् करोति अनन्तरं मध्ये किं भवति एक जीरो भवति अथवा चक्रं भवति शून्यं भवति एवम् एतदेव ख द्वितीयाक्षरं ख किञ्चित् स्ट्रेस् कृत्वा वक्तव्यं किन्तु वयं स्ट्रेस् न अनुभवामः किन्तु उच्चारणे किञ्चित् प्रेशर् कुर्मः ख खे ख लेखनार्थम् एकं सोपानं पुनः पश्यामः Once again, let us see how to write second letter kha. Prathamam sopanam ulta si. Dutiyam, like a pot, the bottom of the pot. Tritiyam, ti. Ti madhye eka chakram, adava zero. Anandram, ti extension. The upari reka, just we are extending that. Line. This is kha. Dvitiya aksharam kha. Okay? Idanim varga dvitiya aksharam tatra kha patitavantah. Agrima aksharam kim cha. Tri likhamaha. Ulta kurmaha. किञ्चित् टिल्ट् कुर्मः किञ्चित् एक्स्टेण्ड् कुर्मः
एक जीरो कुर्मः, टी उपरि टी लिखामः, एतदेव छ छ, प्रथमाक्षरं च द्वितीयाक्षरं च, छ निमित्तं सोपानं किम्? एकम् एकं सोपानं पश्यामः, त्रि अस्ति उल्टा त्रि, अनन्तरं किञ्चित् टिल्ट् कुर्मः, स्लाण्टिङ्ग् कुर्मः, एक्स्टेण्ड् कुर्मः, एक जीरो योजयामः, उपरि टी लिखामः, एतदेव छ। ख जानीमः द्वितीयाक्षरम्, इदानीं छ द्वितीयाक्षरं छ जानीमः, कवर्गस्य द्वितीयाक्षरम्, इदानीं छवर्गस्य द्वितीयाक्षरं समाप्तम्। अग्रिमाक्षरं ठ, बहु सरलं। प्राचीनकाले वयं घटीं दृष्टवन्तः, तत्र किं भवति? पेण्डुलं भवति, पेण्डुलं, पेण्डुलमेव ठ। टी लिखति, पूर्णचक्रं जीरो करोति, पश्यतु तस्य शेप् कथमस्ति, पेण्डुलं यथा अस्ति तथा, अतः एवं पेण्डुलम् इव लिखति, तदेव ठ भवति, द्वितीय ठ। ठ लेखनार्थं सोपानद्वयं, टी लिखति, अधः एक जीरो, एतदेव ठ। तवर्ग द्वितीयाक्षरं जानीमः, इदानीं तवर्गः, तस्य द्वितीयाक्षरं, तस्य उच्चारणं ठ, उच्चारणं ठ, कथं लिखामः पश्यामः। प्रथमम् उल्टा सि, तस्य आरम्भे एक शून्यम् अथवा एक चक्रं, एक जीरो, एक सर्कल्, एक सर्कल् सि, अनन्तरं बाटम् आफ् द पाट्, घटस्य अधस्तनभागः, अनन्तरं टि, एतदेव थ। थ लेखनार्थं सि लिखामः, उल्टा सि भवति, तस्य आरम्भे किं भवति? एकचक्रम्, एकशून्यं लिखामः, एकशून्यम्, अनन्तरं सि भवति, अनन्तरं घटस्य अधस्तनभागः, बाटम् आफ् दि पाट्, अनन्तरं टि, एतदेव थ, एतदेव थ उच्चारणं थ। ख छ ठ थ लिखितवन्तः, अनन्तरं पवर्गस्य द्वितीयाक्षरं फ, कथं लिखामः? पूर्वं प्रथमप लिखामः, अनन्तरं यदा फिजिक्स् मध्ये वेव् इति लेखनार्थम् एक सिम्बल् करोति किल, एवम् एक वेव् करोति, एतदेव फ। प लिखति, प लिखति, तत्र प लिखति, रैट् हेण्ड् सैड् मध्ये एक वेव् सिम्बल् करोति, एतदेव किं भवति? तत् उपरि रेखा किञ्चित् एक्स्टेण्ड् भवति, एतदेव फ, द्वितीयाक्षरं फ। इदानीं वर्गप्रथमाक्षरं क च ट त पठितवन्तः, वर्गद्वितीयाक्षरं ख छ ठ छ फ पठितवन्तः, इदानीं वर्गतृतीयाक्षरं ग ज ड द ब, एतस्य उच्चारणं बहु साफ्ट्, मैल्ड् उच्चारणं भवति, मृदु भवति, बहु साफ्ट् भवति, ग ज ड द ब, एवं तस्य उच्चारणं भवति। कथं लेखनं पश्यामः।
कवर्गस्य तृतीयाक्षरम् अस्ति ग। भवन्तः मैथमेटिक्स पठितवन्तः भवन्तः जानन्ति पै इति एक सिंबल अस्ति पै पै आर स्क्वायर्ड सर्वं पठन्ति किल यानी पै सिंबल एतदेव ग पै करोति चेत् पै लिखति चेत् तदेव कवर्गस्य तृतीयम् अक्षरं ग ग इति भवति। इदानीं जानीमः मैथमेटिक्स अनन्तरं संस्कृतसम्बन्धः अस्ति संस्कृते पै अस्ति पै लिखति तदेव ग तृतीयाक्षरं ग अस्तु अग्रिम अक्षरं चवर्गस्य तृतीयम् अक्षरं प्रथमाक्षरस्य किञ्चित् उल्टा स्टेप् परिवर्तनं करोति स्टेप् चेञ्ज् करोति तदा ज भवति। इदानीं प्रथमाक्षरे किं कुर्मः शयनरेखा यु अस्ति किल प्रथमं यु यु लिखति शयनरेखा लिखति टि लिखति त्रयं योजयति तदेव ज जनगणमन इति वयं देशीयगीतं गायामः किल तत्र ज इति आगच्छति तदेव ज ज निमित्तं प्रथमं यु अनन्तरं शयनरेखा स्लीपिङ्ग् लैन् अनन्तरं टि एतत् त्रयं योजयति एतदेव चवर्गस्य तृतीयम् अक्षरं ज इदानीं ग च अग्रिमाक्षरं किं ज बहु सरलं टि लिखति अधः एस् लिखति एतदेव ड तृतीयाक्षरं ड तृतीयाक्षरं ड बहु सरलं टि प्रथमसोपानं टि द्वितीयसोपानं तस्य अधः यस् तदेव ड तृतीयाक्षरं ड ग ज ड अनन्तरं ग द पूर्वं ट फस्ट् ट पठितवन्तः तत् लिखामः तत्र एक टैल् स्थापयामः ई मध्ये टैल् स्थापितवन्तः किल एक ज़ीरो कृत्वा अधः रेखा भवति एक टैल् एतदेव ट लिखति एक टैल् स्थापयति थर्ड् लेटर् द तृतीयाक्षरं द कवर्ग तृतीयाक्षरं तस्य उच्चारणं द ददाति दानं सर्वं वदामः तत्र द दया द ग ज ड द अनन्तरं ब पवर्गस्य तृतीयाक्षरं ब कथं लिखामः प्रथमं सोपानं टि द्वितीयं सोपानं मध्ये एकचक्रम् अथवा जीरो तृतीयं सोपानं मध्ये एक रेखा एक कट् एतदेव ब बलम् इति वदामः ब तृतीय अक्षरं ब लेखनार्थं पवर्गतृतीयाक्षर अक्षरं ब लेखनार्थं सोपानत्रयं प्रथमसोपानं किं टि द्वितीयसोपानं किं मध्ये एकचक्रं शून्यम् अनन्तरं तन्मध्ये एकरेखा एक रेखा कट् एतदेव किं भवति तृतीयाक्षरं ब भवति ब भवति। इदानीं कवर्गस्य प्रथमाक्षरं द्वितीयाक्षरं तृतीयाक्षरं पठितवन्तः चवर्गस्य प्रथम द्वितीय तृतीयाक्षरं कवर्गस्य प्रथम द्वितीय तृतीयाक्षरं कवर्गस्य प्रथम द्वितीय तृतीयाक्षरं पठितवन्तः
पवर्गस्य प्रथम द्वितीय तृतीय अक्षरं पठितवन्तः। इदानीं चतुर्थ अक्षरं भवति। प्रथमाक्षरं क च ट त प। द्वितीयाक्षरम् उच्चारणं किञ्चित् स्ट्रेस् कृत्वा स्ट्रेन् उच्चारणं कुर्मः ख च ठ थ थ। अनन्तरं तृतीयाक्षरं बहु मैल्ड् भवति, मृदु भवति, तस्य उच्चारणं ग ज द ग ब। वयं पठितवन्तः। इदानीं चतुर्थम् अक्षरं बाम् ब्लास्टिङ्ग् अक्षरं भवति। उच्चारणसमये बहु उदरतः अस्माकम् उदरतः शब्दः आगच्छति भो इति, तादृशं तस्य उच्चारणं सौण्ड् भवति। तमिळ्नाडुमध्ये शिवकाशी इति एकस्थानम् अस्ति, तत्रैव क्राकर्स् सर्वं निर्माणं कुर्वन्ति, अतः तमिळ्नाडुमध्ये फोर्थ् लेटर् शिवकाशी लेटर् इति विनोदेन छात्राः वदन्ति, कारणं तत्र क्राकर्स् आटम् बाम् सर्वं भवति, आटम् बाम् विस्फोटनं भवति चेत् कथं भवति ध्वनिः शब्दः, एवम् उच्चारणं भवति, अतः शिवकाशी लेटर्स् इति विनोदेन छात्राः वदन्ति। इदानीं चतुर्थ लेटर् घ झ ध ध भ कथं लिखामः पश्य। घ त्री लिखति, उल्टा करोति, किञ्चित् एक्स्टेण्ड् करोति, टी लिखति, एतदेव घ घटः वदामः किल, मेघः घ। अतः शब्दः कथं भवति, प्रथमाक्षरं क, फोर्थ् लेटर् चतुर्थाक्षरं घ, बाम् विस्फोटनमेव भवति शब्दः घ इति, यु केन् फील् द वैब्रेशन् वैल् प्रनौन्सिङ्ग् दि फोर्थ् लेटर् घ क घ। घ लेखनार्थम् एक सोपानं पश्यामः, त्री अस्ति, त्री किं करोति, उल्टा करोति, किञ्चित् टिल्ट् करोति, एक्स्टेण्ड् करोति, टि लिखति, एतदेव घ। चतुर्थ कर्गस्य चतुर्थम् अक्षरं घ। इदानीं सवर्गस्य चतुर्थम् अक्षरं बहु परिचितम् अक्षरमस्ति, वयम् अ आ इ पठितवन्तः किल, इ, अतः प्रथमम् इ लिखामः, इ एस् टैल्, एतदेव इ पठितवन्तः। इदानीं समीपे टि लिखामः, द्वयं मध्ये योजयामः, एतदेव झ झ झ इति भवति। प्रथमाक्षरं च चतुर्थाक्षरं झ, चतुर्थाक्षरं झ घ झ पठितवन्तः। इदानीम् अग्रिमम् अक्षरं पुनः एकवारं झ कथम् इति पश्यामः, अनन्तरं झ गच्छामः। प्रथमम् इ लिखामः, इङ्ग्लिश् देवनागरी इ, अनन्तरं समीपे एक टि लिखामः, द्वयं मध्ये योजयामः, एतदेव झ, एतदेव झ। इदानीं घ झ अग्रिमाक्षरं घ कथम् इति पश्यामः। घ प्रथमं कवर्गस्य प्रथम अक्षरं लिखामः, ट, फस्ट् लेटर् आफ् ट, अनन्तरं तत्र एकशून्यं एक सर्कल्
कुर्मः। एतदेव चतुर्थाक्षरं ढ ढ ढ लेखनार्थं सोपानत्रयम्। टी लिखति सी लिखति तदा ट इति भवति, अतः ट लिखावः। अनन्तरं तत्र एक शून्यं योजयामः, एक सर्कल् योजयामः, एतदेव ढ ढ चतुर्थ ढ टवर्गस् चतुर्थम् अक्षरं ढ। इदानीम् अग्रिम अक्षरम् अस्ति ध। एतावत्पर्यन्तं घ ज ध पठितवन्तः, इदानीं ध। तस्य लेखनार्थं प्रथमं घ लिखामः। घ कथं लिखामः? त्रि उल्टा त्रि, किञ्चित् टिल्ट् कुर्मः, एक्स्टेण्ड् कुर्मः, टि योजयामः, किल? अत्र किञ्चित् आल्ट्रेशन् करणीयम्। तत्र आरम्भे एकचक्रं योजयामः, एकचक्रं योजयामः, एकशून्यं योजयामः, अनन्तरं टि योजयामः, एतदेव ध धनम् इति वदामः, तत्र ध ध कथं लिखामः एकवारं सोपानक्रमेण पश्यामः। त्रि अस्ति, उल्टा त्रि, किञ्चित् टिल्ट् करोति, अनन्तरम् आरम्भे एकशून्यं योजयति, अनन्तरं टि। पश्यतु घ अस्ति, ध अस्ति, कः भेदः? घमस्ति मध्ये शून्यं नास्ति, ध मध्ये एकशून्यम् अस्ति, एतदेव। अतः ध अपि पठितवन्तः। घ च ध ध अग्रिमाक्षरम् अस्ति, अवर्गस्य चतुर्थम् अक्षरं भ। भारतम् इति वदामः, अस्माकं देशस्य नाम किं? भारतम्। भ कथं लिखामः? पश्यतु एकं लिखति, पूर्वम् एकचक्रं लिखामः, चक्रम्, अनन्तरम् एकम्, पुनः एकचक्रम्, अनन्तरं शयनरेखा, स्लीपिङ्ग् लैन्, अनन्तरं टि, एतदेव भ, एतदेव भ। भ लेखनार्थं सोपानं, प्रथमसोपानमस्ति चक्रं, प्रथमम् एक सर्कल्, अनन्तरं किम्? एकम्, पुनः चक्रं, शयनरेखा, अनन्तरं टि, एतदेव भ, एतदेव भ। एवं कवर्गस्य चतुर्थम् अक्षरं घ, चवर्गस्य चतुर्थम् अक्षरं झ, टवर्गस्य चतुर्थम् अक्षरं ध, टवर्गस्य चतुर्थम् अक्षरं ध, पवर्गस्य चतुर्थम् अक्षरं भ, वयं पठितवन्तः। एवं कवर्ग चवर्ग टवर्ग, प्रथमाक्षरं कवर्ग चवर्ग टवर्ग तवर्ग पवर्ग, प्रति वर्गम्, इन् ईच् ग्रूप् वि हव् लर्न् फस्ट् लेटर्, सेकेण्ड् लेटर्, थर्ड् लेटर् अण्ड् फोर्थ् लेटर्, वि नो हौ टु रैट् अण्ड् वि नो हौ टु प्रनौन्स् द लेटर्, ओके? नौ द फिफ्त् लेटर् वि हव् लर्न्. इदानीं प्रथमम् अक्षरं पठामः. मा ञ अण्णा न म,
पंचम अक्षर कवर्गस्य पंचमम अक्षरम मा कवर्गस्य पंचमम अक्षरम न्या कवर्गस्य पंचमम अक्षरम ण कवर्गस्य पंचमम अक्षरम न पवर्गस्य पंचमम अक्षरम मा इदानीं कथं लेखनम् उच्चारणं जानीमः मा न्या ण न मा इदानीं तस्य लेखनं कथम् इति पश्यामः कवर्गस्य पञ्चमाक्षरं मा न्या ण इति वदामः कथं ण लिखामः उच्चारणं ण कथं लिखामः प्रथमसोपानं टि अनन्तरं यस् कुत्र पूर्वं लिखितवन्तः टि एस् इति तृतीय लेटर् ड अस्ति एवमेव अस्ति तृतीय लेटर् ड भवति थर्ड् लेटर् ड भवति किन्तु अत्र समीपे एकं बिन्दु स्थापयामः तदा ङ इति भवति तस्य उच्चारणं ङ लेखनार्थं प्रथमं किं कुर्मः तृतीय डकारं लिखामः ड टि एस् अनन्तरं समीपे एकं बिन्दु एतदेव मा इदानीम् अग्रिमाक्षरं ञ चवर्गस्य पञ्चमम् अक्षरं ञ कथं लिखामः सि अस्ति तत् उल्टा उल्टा सि समीपे टि त्रयं योजयति एतदेव ञ मा कवर्गस्य पञ्चमाक्षरं मा चवर्गस्य पञ्चमाक्षरं ञ ञ्या लेखनार्थं कति स्टेप्स् कति सोपानानि प्रथमसोपानम् उल्टासि द्वितीयसोपानं तृतीयसोपानं द्वयं मध्ये योजयति सोपानत्रयं त्रीणि सोपानानि ज्ञालेखनार्थं त्रीणि सोपानानि उल्टासि टि मध्ये योजयति एतदेव ज्ञा इदानीं कवर्गस्य पञ्चमाक्षरं जानीमः चवर्गस्य पञ्चमाक्षरं जानीमः अग्रिमं टवर्गस्य पञ्चमाक्षरं कथं लिखामः पश्यामः यु इङ्ग्लिष् मध्ये यु लिखति किल यु समीपे एक टि यु उपरि रेखा अपि भवति टि यदा लिखति टि लैन् एक्स्टेण्ड् भवति यु उपरि रेखा अनन्तरं टि करोति तदा किं भवति अण्ण तवर्गस्य पञ्चम अक्षरं ण गुणः इति वदामः गुणत्रयविभागयोगः इति भगवद्गीतायाम् आगच्छति गुण तत्र ण ण लेखनार्थं प्रथमं किं लिखामः यु लिखामः अनन्तरं टि तत्र उपरि किं भवति एका रेखा अनन्तरं टि योजयति ण भवति टवर्गस्य पञ्चम अक्षरं ण मा ज्ञा ण इतोपि अक्षरद्वयमेव अस्ति किम् अग्रिमक्षरं किं न टवर्गपञ्चमाक्षरं न कथं लिखामः प्रथमम् एकचक्रं शयनरेखा एतदेव न एतदेव न टवर्गपञ्चमाक्षरं न अस्ति नास्ति इति वदामः न अस्ति तदेव नास्ति इति वदामः न नासिका तत्र न इति आगच्छति किल न तत्र न तद् दीर्घाक्षरं न इति भवति अतः
न लेखनार्थं सोपानत्रयम्। प्रथमसोपानं किम्? एकचक्रं। द्वितीयं सोपानं शयनरेखा। तृतीयसोपानं टी। एतदेव न। इदानीम् अग्रिमाक्षरं मा। अग्रिमाक्षरं मा। मा न्या न अनन्तरं न। इदानीं मा लेखनीयं। तदर्थं पश्यतु, पवर्गस्य अन्तिमाक्षरं किमस्ति? भ। अत्र किञ्चित् आल्ट्रेशन् करणीयं, करोति तद् मा भवति। पवर्गं प्रथमं किं कुर्मः? एकचक्रम्, एकं चक्रं, शयनरेखा, टि। इदानीं मा लेखनार्थम् आरम्भे एकचक्रमस्ति किल, चक्रं न भवति, चक्रं निष्कासयामः। टि अस्ति किल, तत् एक्स्टेण्ड् कुर्मः रेखा। एतदेव मा। अतः एकं चक्रं टि, टि तस्य उपरि रेखा किं भवति? एक्स्टेण्ड् भवति, दीर्घं भवति, तावदेव मा। भ आल्टर् करोति, मा भवति। इदानीं मा अपि पठितवन्तः। पञ्चविंशति अक्षराणि वयं पठितवन्तः। कवर्गः, चवर्गः, टवर्गः, कवर्गः, पवर्गः इति पञ्चविंशति अक्षराणि। प्रतिवर्गम्, इन् ईच् ग्रूप् देर् आर् फैव् लेटर्स्, सो देर् आर् फैव् ग्रूप्स्, सो टोटलि 25 लेटर्स्, सो वि हाव् लर्न्ड् 25 लेटर्स्। सो वन्स् अगैन् लेट् अस् लर्न् दि प्रोनौन्सियेशन्, उच्चारणं पठामः। प्रथमं प्रथमाक्षरं, वर्ग प्रथमाक्षरं, फस्ट् लेटर्स्, वेरि नार्मल् सौण्ड् वितौट् स्ट्रेस् आर् स्ट्रेन्, वि हव् टु प्रोनौन्स्। क, च, ट, त, प। सेकेण्ड् लेटर्स् वित् स्ट्रेन् प्रेशर्, वि हव् टु प्रोनौन्स्। तस्य उच्चारणं किञ्चित् कठिनं भवति, ख। So we have to take some efforts. Kha, cha, tha, tha, pha. Third letter, mild sound. Mrudu, shabdha bol. Ga, ja, da, da, va. Chaturthaksharam, fourth letter. Vam, vispotanam. इव भवति, घ, घ, ध, ध, भ। अनन्तरं फिफ्त् लेटर्स्, नार्मलि यु आर् यूसिङ्ग् द नोस् नेसल् सौण्ड् भवति, मा, न्या, ना, न, मा। एवं पञ्चविंशति अक्षराणि पठितवन्तः। इदानीम् एतत् सर्वं ग्रूप् अस्ति, वर्गः अस्ति, वर्गीयव्यञ्जनम् इति वदामः। अग्रिम अक्षराणि अष्ट अक्षराणि सन्ति, वर्गः न भवति, पृथक् अक्षराणि भवन्ति, सेपरेट् लेटर्स्, या, र, ल, व, श, ष, स, ह। एव अष्ट अक्षराणि कथम् उच्चारणं, कथं लेखनम् इति पश्यामः। भगिनि किञ्चित् ब्रेक्, जलं पिबामि। इदानीं य, मा अनन्तरं य लिखामः। कथं य
यदि पश्यामः या लेखनार्थं निमिषा लिखितवन्तः किल तवर्गस्य द्वितीयम् अक्षरं थ तत्र किञ्चित् आल्ट्रेशन् करणीयं तदा या भवति थ मध्ये किमस्ति आरम्भे एकचक्रमस्ति किल अनन्तरं किमस्ति उल्टा सी अस्ति वा अनन्तरं बाटम् आफ् द पाट् अस्ति वा अनन्तरं टी अस्ति वा अत्र या यदा लिखति तदा चक्रं निष्कासयतु टी एक्स्टेण्ड् करोतु रेखा एतदेव या उल्टा सी बाटम् आफ् द पाट् अनन्तरं टी एवं लिखति तदेव य य यानं सर्वं वदामः य इति ह्रस्व य या लेखनार्थं किं कुर्मः थ इव भवति किन्तु थ मध्ये चक्रमस्ति आरम्भे एकचक्रम् एक सर्कल् अस्ति तत् सर्कल् निष्कासयामः सर्कल् न लिखामः अनन्तरं यदा टि अस्ति टि एक्स्टेण्ड् कुर्मः उपरि रेखा अस्ति किल टि उपरि रेखा तत्र रेखाम् एक्स्टेण्ड् कुर्मः दीर्घीकरणं कुर्मः तदा किमक्षरम् आगच्छति य य इति अक्षरम् आगच्छति इदानीं जानीमः य अनन्तरं र अग्रिमाक्षरं र र लेखनार्थं प्रथमं सोपानमस्ति उल्टा सि अनन्तरम् अधः एक स्लाण्टिङ्ग् स्ट्रोक् उपरि रेखा एतदेव र र र लेखनार्थं सोपानत्रयं प्रथमसोपानम् उल्टा सि द्वितीयसोपानं स्लाण्ट् स्ट्रोक् उपरि रेखा तृतीयं सोपानम् उपरि रेखा एतदेव र करः नरः सर्वं वदामः र र य र अग्रिमाक्षरं ल कथं लिखामः प्रथमं सोपानमस्ति स्माल् एम् इङ्ग्लिष् मध्ये केपिटल् एम् स्माल् एम् इति वदामः किल तत्र स्माल् एम् लिखामः अनन्तरम् एक टि योजयामः तदेव ल ल ल लेखनार्थं सोपानद्वयं प्रथमसोपानं स्माल् एम् द्वितीयसोपानं टि एतदेव ल य र ल अक्षरत्रयं पूर्णतया पठितवन्तः पञ्चविंशति अक्षराणि 25 लेटर्स् आल्रेडि वि हव् लर्न्ड् नौ वि हव् लर्न्ड् त्री मोर् सो 28 लेटर्स् अष्टाविंशति अक्षराणि वयं पठितवन्तः अग्रिमाक्षरं पठामः वा वा निमित्तं पूर्वं वयं पवर्ग अक्षरं पठितवन्तः प फ ब भ म तत्र तृतीयाक्षरं ब कथं लिखामः टि लिखामः मध्ये एकचक्रं लिखामः अनन्तरम् एक कट् भवति किल यद् कट् निष्कासयति इफ् यु रिमूव् द कट् एतदेव व भवति इट् बिकम्स् व टि लिखति मध्ये एक चक्रं लिखति तदेव व भवति व लेखनार्थं द्वयमेव सोपानद्वयं टि अनन्तरं चक्रं मध्ये चक्रम् एतदेव व य र ल व वयं लिखितवन्तः अग्रिमम् अक्षरं पश्यामः अहम् आर्डर् किञ्चित् चेञ्ज् करोमि अनन्तरं यदा पूर्णं पश्यामः तदा आर्डर् मध्ये पश्यामः लेखननिमित्तं
अहम प्रथम किंचित आर्डर परिवर्तन करोमि। ह ह इति अक्षरमस्ति, प्रथमं टी लिखामः। ह ह टी एस अनन्तरं एक सी एस मध्यतः एक सी एतदेव ह ह यदा हासं करोति ह इति भो ह ह इति उच्चारणार्थं कथं लिखामः। प्रथमं सोपानं टी, द्वितीयं सोपानं एस, एस मिडल तः मध्यभागतः एक सी तृतीयं सोपानम्, एतदेव ह ह एव ह लेखनार्थं सोपानत्रयं दृष्टवन्तः टी एस सी। टी लिखामः, एस लिखामः, एस मध्यभागतः एक सी लिखामः, एतत् ह। इदानीम् अग्रिमम् अक्षरं पश्यामः, ष षट् इति वदामः किल, एकं द्वे त्रीणि चत्वारि पञ्च षट् समान उच्चारणं ष, तद् कथं लिखामः। पवर्गः अस्ति प, प्रथमं प लिखामः, प लिखामः, तत्र एक कट् कुर्मः, प अस्ति तत्र मध्ये एक कट्, एतदेव ष षट् पञ्च अनन्तरम् आगच्छति षट्, तस्य उच्चारणं षट्, मेष ऋषभ ष उच्चारणं ष, अतः ह जानीमः ष जानीमः, ष लेखनं कथं, प लिखामः मध्ये एक कट् एक क्रास् कुर्मः, एतदेव किं भवति ष इति भव ष। अग्रिमम् अक्षरमस्ति, तस्य उच्चारणम् अस्ति स स, संस्कृतं पठामि संस्कृतं नित्यम् इति प्रार्थनां कुर्मः, संस्कृतं स इति कथं लिखामः। प्रथमं सोपानम् अस्ति, र लिखितवन्तः किल, या र उल्टासि एक स्लाण्टिङ्ग् स्ट्रोक्, समीपे एक टी लिखामः, द्वयं योजयामः, मध्ये योजयामः, र लिखामः, टी लिखामः, टी उपरि रेखा किं भवति जायिन् भवति, मध्ये अपि एक जायिन् जायिनिङ्ग् रेखा भवति, एतदेव स संस्कृतं, तत्र स सदा, तत्र स पूर्वं ष पठितवन्तः, इदानीं स, इतोपि एकम् अक्षरम् अस्ति तस्य उच्चारणमस्ति श, शक्तिः इति वदामः, श शक्तिः, शम्भुः, शरत्कालः श, शिवः श इति उच्चारणमस्ति, तस्य लेखनं कथम् इति पश्यामः। प्रथमम् एक चक्रम्, अनन्तरम् उल्टासि, पुनः एकचक्रम्, एक स्लाण्टिङ्ग् रेखा, स्लाण्टिङ्ग् स्ट्रोक्, अनन्तरम् एक टी,
किं करोति द्वयं योजयति उपरि द्वयं योजयति एतदेव शक्तिः शिवः तत्र श लेखनार्थं प्रथमं किं कुर्मः एकचक्रं लिखामः अनन्तरम् उल्टासी अनन्तरं चक्रम् एक स्लैंटिंग स्ट्रोक अनन्तरं टी टी उपरि रेखा भवति द्वयं स्पर्शनं करोति एतदेव श सामान्य क्रमः अस्ति श श स ह एवमेव क्रमः किन्तु लेखननिमित्तम् अहं किञ्चित् आर्डर् परिवर्तनं कृतवान् पुनः एकवारं सम्पूर्णं पठामः सम्पूर्ण अक्षराणि वयं पठामः कवर्गः कवर्गे पञ्च अक्षराणि क ख ग ख म इदानीं चवर्गः चवर्गे पञ्च अक्षराणि च छ य झ ञ अनन्तरं टवर्गः टवर्गस्य पञ्च अक्षराणि भवन्ति ट ठ ड ढ न अग्रिमवर्गः तवर्गः तवर्गे पञ्च अक्षराणि त थ द ध न अन्तिमवर्गः अस्ति पवर्गः पवर्गे पञ्च अक्षराणि भवन्ति प फ ब ध म अनन्तरम् एतत् सर्वं ग्रूप् अस्ति वर्गीयव्यञ्जनानि अन्य अष्ट अक्षराणि सन्ति वर्गः न भवति पृथक् अक्षराणि भवन्ति य र ल व य र ल व अनन्तरं श शक्तिः श श षट् ष स संस्कृतं स ह हयः ह इव त्रयस्त्रिंशत् व्यञ्जनाक्षराणि सन्ति इति वयं पठितवन्तः भवन्तः यदा यदा समयः भवति तदा तदा वीडियो शृणोतु पश्यतु टिप्पणीपुस्तके नोट्बुक् मध्ये लेखनं कृत्वा अभ्यासं करोतु अभ्यासेन सर्वं सरलं भवति साध्यं भवति भगवतः श्रीकृष्णस्य वाक्यमस्ति अभ्यासेन एव कौन्तेय इति भगवान् उक्तवान् अस्ति अतः वयं सर्वे यदि निरन्तरम् अभ्यासं कुर्मः लेखन अभ्यासं कुर्मः अक्षरलेखनं बहु सरलं भवति यदि अक्षराणि जानीमः पठनं सरलम् अस्तु अत्र व्यञ्जनाक्षरे वयं क इति पठितवन्तः किल वस्तुतया एक्चुअली देर् आर् टू लेटर्स् वन् इस् इक् अनदर् इस् अ काम्बिनेशन् आफ् टु इक् अण्ड् अ इट् बिकम्स् क हौ टु रैट् इक् First we write ka, below that a slanting stroke. This is ik, ik sound. If you add a sound, ik, a, ka, ka. So far we have learnt 33 letters. In all letters we have added a sound. Otherwise it is very difficult to pronounce. Uchcharanam bahu kathinam bhavati. Ataha saukarya nimittam
वयम् अ योजितवन्तः एवम् इक् अ योजयति क भवति इक् आ योजयति का भवति इक् ई योजयति की भवति इक् ऊ इक् ई भवति की इक् ऊ कू इक् ऊ कू इक् ऋ कृ इक् ऋ कृ इक् ए के इक् ऐ कै इक् ओ को इक् औ कौ इक् क उपरि एक बिन्दु स्थापयति कम् क समीपे विसर्गं स्थापयति कः एवं वयम् अन्यस्वराक्षरम् अपि योजयित्वा लेखितुं शक्नुमः तस्य पठनम् अग्रिमवर्गे कुर्मः भवन्तः एतावत्पर्यन्तं यत् पठितवन्तः whatever we have learnt kindly practice it then it is very easy to learn the other letters samyuktaksharas and easily we can read and write devanagari and sanskritam okay mitrani mahan santoshah asti bhavantah bahu shraddhaya pathanti श्रद्धावान् लभते ज्ञानम् अतः भवन्तः इतोपि श्रद्धया पठन्तु संस्कृतज्ञानसम्पादनं कुर्वन्तु इति प्रार्थनां कृत्वा विरमामि धन्यवादः